अथ अभयसंस्तवः यस्मान्मयि दयालुस्त्वम् आभिमुख्यं पुराकरोः तस्मात् कदापि कुत्रापि कुतोऽभिरभयं मम त्वद्दयार्द्रदृशा दृष्टा ब्रह्माद्या लोकपालताम् अगमन्निगमोद्धतः क्व दैन्यं क्व च ते दया यं पासि त्वं किं पुरुषे सोऽत्र साक्षी कपीश्वरः तथा विभीषणः साक्षी दिवि साक्षी ध्रुवो ध्रुवः भुवोऽधस्ताद्बलिः साक्षी यद्वार्यद्यापि वर्तसे धरा च साक्षिणी या प्राग् वराहवपुषोद्धृता वेदश्च साक्षी यद्ग्रन्थं बिभर्षि करपङ्कजे गिरिश्च मन्दरः साक्षी देवाश्चाध्वनिचूर्णिताः भवः साक्षी भस्मदैत्या भस्मीकरणविक्रमा दक्षः साक्षी रक्षितो यः त्वया देवर्षि संसदि द्रौपदी च तथा साक्षिण्यक्षयाम्बरदायका सौभद्रस्य सुतः साक्षी यन्द्रौण्यस्त्रादजीवयः सुधा दृष्टिवृता शेषा स्वसैन्योज्जीवनैकदा कपिसेना साक्षिणी सा प्रह्लादा जामिलावपि भूयो भूयो साहचर्यात् व्याप्तिर्निर्णीयते किल अतस्त्वन्नियमेनासि भक्तानां भयभञ्जनः अकुतश्चिद्भयं प्राह यतस्ते पादसेवनं स्मृतिर्भागवताख्या तद्व्याप्तिराप्तोक्तितोऽप्यभूत् दशदिक्षु सदा सद्भ्यः सतां भयजिहीर्षया दशश्लोक्या वादिराजः चकाराभयसंस्तवम् इति श्रीभाविसमीरवादिराजतीर्थश्रीचरणविरचितः अभयसंस्तवः।